व्याख्यानस्य आरम्भः स्यात् ततः पूर्वम् एकं मङ्गलश्लोकं प्रस्तौमि अनन्तरं च व्याख्यानं क्रियते। कान्तिः सिता मृषति निन्दितशारदेन्दुर् यत्रैकतो विलसितामसिताङ्गशोभाम् वृन्दावनेऽपि कृतयामुनगाङ्गसङ्गम् राधा मुकुन्दयुगलं तदहं नमामि। राधा मुकुन्दयुगलं तदहं नमामि। सर्वेभ्यो नमो नमः। यथा भवन्तः जानन्ति यत् स्वतंत्रतायाः 75तमं वर्षं भारत सर्वकार द्वारा संपूर्णेपि भारतवर्षे अमृत महोत्सव रूपेण आमन्यते। विश्वविद्यालयाः, महाविद्यालयाः, अकादम्याः यावन्ति शैक्षणिक शिक्षण संस्थानानि सर्वाण्यपि यथा सुविधं शैक्षणिक अमृत महोत्सवं पुरस्कुर्वन्तः सन्ति। क्रमेस्मिन् हरियाणा संस्कृत अकादमी साप्ताहिकीं व्याख्यानमालाम् आयोजयति। तत्र व्याख्यानानि भारतवर्षस्य लब्धकीर्तिभिः विद्वद्भिः प्रस्तुतानि। तस्मिन् क्रमे अहमपि भवतां पुरतः अस्मि। अस्य संस्कृत अकादम्याः ये खलु अस्याः व्याख्यानमालायाः सूत्रधाराः, स्वनामधन्याः प्रथितचारुचरित्राः विद्वांसः डॉक्टर दिनेश शास्त्री महोदयाः ये च निदेशकाः खलु हरियाणा संस्कृत अकादम्याः। तथा एतान् अभिनन्द्य प्रणम्य तथा च कार्यक्रमस्यास्य समन्वयकाः आचार्याः डॉक्टर अशोक कुमार महाभागाः तथा च अस्य संपूर्णस्य कार्यक्रमस्य संयोजकाः डॉक्टर रत्नेश कुमार महाशयाः एवंच आमुख पटले सजीव प्रसारणम् अमुं पश्यताम् आचार्याणां तथा च संस्कृतानुरागिणां विदुषां कृतेपि अभिनंदनं प्रणामांच समर्प्य प्रकृत विषयम् अनुसरामि निपातार्थ विमर्शः। तत्र व्याकरण शास्त्रे शब्दार्थ विवेचन दृष्ट्या द्विधा ग्रंथ परंपरा दृश्यते। एका शब्द ग्रंथ रूपा अपरा च अर्थ ग्रंथ रूपा च। प्रकृति प्रत्यय रूपेण पदानि विभज्य लोपागम वर्ण विकारिभिः कार्यैः अर्थानुरोधेन
शब्द सिद्धि यदा क्रियते एतादृशाः ग्रन्थाः शब्द ग्रन्थाः प्रक्रिया ग्रन्थाः इत्येवं रूपेण व्याकरण शास्त्रे प्रसिद्धाः। शब्द ग्रन्थानां व्याकरण शास्त्रे शब्द सिद्धि मुख्यांगत्वात् संख्या सुबहुतरा नामान्यपि उल्लेखितानि संप्रत्येव उल्लेखितानि महती च संख्या वर्तते अर्थग्रन्थापेक्षया। अर्थग्रन्थेषु यदि दृष्टिं क्षिपामः तर्हि यदर्थ विवेचनं भवति शब्द ग्रन्थेषु निर्दिष्टां शब्द सिद्धिं हृदि निधाय अर्थ ग्रन्थाः प्रवर्त्यन्ते। तत्र पाणिनि व्याकरण शास्त्रस्य अष्टाध्यायी नामको ग्रन्थः यश्च अस्याः परंपराया आधारभूतो ग्रन्थः स शब्द ग्रन्थः तथापि शब्द सिद्धौ कर्तव्यायां स्थाने स्थाने विशेषतः प्रत्यय विधि सूत्रेषु अर्थ निर्देशोपि दृश्यते। अतः अर्थ ग्रन्थानाम् अयं ग्रन्थः मूलभूतः इति वक्तुं शक्नुमः। पाणिनि सूत्र प्रणयनानन्तरम् आचार्य व्याधिना शब्द स्वरूप शब्द नित्यत्व द्रव्याभिधायित्वादि विषय को अर्थ ग्रंथ संग्रह नाम को लिखितः यश्च लक्ष्य श्लोकात्मकः आसीत् तस्य उल्लेखः महाभाष्यस्य पस्पशायां मिलति। क्रमेऽस्मिन् बहवः अर्थग्रन्थाः दृश्यन्ते। तत्र राराजते अयं निपातार्थ विमर्श नामको विषयः। परन्तु शब्द ग्रंथाध्ययनं बिना अर्थ ग्रंथानाम् अध्ययनेन न संभवति। तो निश्चप्रचम प्राथम्येन शब्द ग्रंथे निपात विषयिणी चर्चा किमस्ति अयं विषयः समुपस्थाप्यते। अष्टाध्याय्यां ताम् आश्रित्य ग्रंथेष्वपि सिद्धांत कौमुद्यां सूत्रमस्ति प्रागीश्वरान् निपाताः। तर्हि आचार्य पाणिनिना निपाताधिकारकं शास्त्रं प्रागीश्वरान् निपाता इति निर्मितम्। तत्र रीश्वर पद घटितम् अधिरीश्वरे इति सूत्रं यावत् प्राङ् निपाताः इति पदद्वयम् अधिक्रियते। अत्र एका शंका भवति यत् सूत्रमिदं निपात संज्ञां करोति तथा च एवं वदन्तु यदयं संज्ञाधिकारः उत्तर सूत्रेषु उत्तरोत्तरं संबन्धः इति धिया उत्तर सूत्रेषु
अस्य अधिकारसूत्रस्य सम्बन्धो भवति। तं सम्बन्धमाश्रित्य प्राङ् निपात इति पदद्वयम् क्रियते। तर्हि यावत्या अपि संज्ञाः तासां कृते अयं संज्ञाधिकारः उपजीव्यत्वेन भवन्तः अवगच्छन्तु। अर्थात् प्राङ् निपात अनन्तरम् उपसर्गाः उपसर्गसंज्ञकाः प्रादयः भवन्ति एवं कृत्वा। परन्तु विचारणायामस्यां भवन्तः चिन्तयन्तु यत् सूत्रमस्ति आकडारादेका संज्ञा। कडारः कर्मधारे इत्यतः प्राक् एकस्य एकैव संज्ञा या परानवकाशः च। तर्हि संज्ञाद्वयोः यदि यत्र बाध्यबाधक भावः स्यात् तर्हि निश्चयेन सामान्य निपात संज्ञायाः अधिकारभूतायाः विशेष उपसर्गादि संज्ञाभिः बाधनं स्यात्। अतः अत्र विचारणीयमस्ति यत् रीश्वरात् इति किमस्ति। प्राग्रीश्वरान् निपातः सूत्रेऽस्मिन् पंचमी अस्ति। तो पंचम्यनुपपत्त्या निश्चयेन प्राङ् पदस्य अध्याहारः भविष्यत्येव। पुनः प्राङ् ग्रहणस्य का आवश्यकता। तर्हि तदेव तत्र प्राङ् ग्रहणम् अधिकारार्थम् इति आचार्याः तत्त्वविदः निश्चिन्वन्ति। तर्हि निश्चयेन यतोहि निपात संज्ञा उपजीव्यत्वेन अत्र विद्यते उपसर्गादि संज्ञा। तो निश्चयेन प्राङ् निपाताः सन्तः अनन्तरम् उपसर्ग संज्ञकाः भवन्ति। इत्येवं कृत्वा अत्र संज्ञयोः बाध्य बाधक भावः न अपितु समावेशः। उभयोः अत्र समावेशो भवति। तेन प्राङ् निपाताः सन्तः उपसर्ग संज्ञकाः गति संज्ञकाः इत्येवम् अर्थेन निपात संज्ञायाः उपजीव्यतया उत्तरोत्तर संज्ञया न बाधः। निपात शब्दः अत्रत्यः अर्षाद्यजन्तः अनेकेषु अर्थेषु निपातोस्ति एषाम् इति घयन्त निपात शब्दात् अचि निपाता इति सिद्ध्यति। एतत् फलितमेव निपाताश्चानेकार्थकाः इत्येवम् उक्तिः संगच्छते। व्याकरण शास्त्रे निपातत्वेन उपसर्गैः सार्धं तदतिरिक्त साक्षादयः सर्वेपि शब्दाः गृह्यन्ते। तादृशाः ते च द्योतकाः एव। अत्र निपातानां विषये यद्यपि यत्र तत्र शास्त्रेषु उपसर्गाणां कृते अन्यः सिद्धान्तः द्योतकत्वम् उपसर्गाणां सर्वतंत्र सिद्धं, परंतु उपसर्गान्तराणां निपातानां विषये भिन्ना मति विद्यते। तर्हि परंतु व्याकरण शास्त्रे निपातत्वेन समेषां द्योतकत्वमेव। कुतः इति चेत् प्रस्तूयते। ते च द्योतकाः द्योतकत्वं च किं
इति जिज्ञासायाम् अनुभूयते सुखम साक्षात् क्रियते गुरुः इत्यादौ प्रतीयमानानुभवादि निरूपिता शक्ति धातोः प्रथमने मन निपा द्योतकत्वं प्रस्तावात् पूर्वं पक्षत्रयाणां प्रस्तावना क्रियते अनन्तरं द्योतकत्वस्य संघटनम् उपास्यते तावत् पक्षत्रयस्य उपस्थापना श्रवन्तु तावत् अनुभूयते सुखं साक्षात् क्रियते गुरुः अत्र प्रतीयमानानुभवादि निरूपिता शक्ति धातौ उपसर्गे उपसर्ग विशिष्टे धातुआ मन्ने अनुभवादि निरूपिता या शक्ति खलु अत्र दृश्यते सा कुतः तस्य निरूपकः कः तर्हि मन्ने धातौ शक्ति उपसर्गे शक्ति उपसर्ग विशिष्टे धातुआ शक्ति इति त्रयः पक्षाः अत्र पुरतः आयान्ति चेत् प्रथमे पक्षे विचारः क्रियते तर्हि उपसर्ग रहिते भवति इत्यादावपि अनुभव रूपार्थस्य प्रतीत्यापत्तेः अतः धातौ एव चेत् तादृशी शक्ति स्वीक्रियेत तर्हि स्वातंत्र्येण यदा भवति इति तिङन्तस्य प्रयोगः क्रियते तर्हि सा क्रियाकर्मकत्वेनैव उपस्थिता भवति तत्र तु अनुभवादि रूपं फलं नैव दृश्यते अतः अत्र आयाति यत् प्रथमः पक्षः माने धातौ तादृशी शक्ति इत्येवं वक्तुं न शक्यते द्वितीयः पक्षः उपसर्गे तर्हि सोऽपि पक्षः न अनुसरणीयः यतो हि अनुभव रूपस्यार्थस्य उपसर्गार्थत्वे यदि उपसर्गस्यार्थः सः तर्हि अप्रकृत्यर्थतया यतो हि प्रकृतित्वेन तत्र भू धातुः तर्हि अप्रकृत्यर्थतया तत्र आख्यातार्थस्य अनन्वयापत्तिः पुनश्च प्रत्ययानां विषये अस्ति किं प्रकृत्यर्थान्वित स्वार्थबोधकत्वम् अस्ति तर्हि अस्याः व्युत्पत्तेरपि विरोधः पुनश्च अनुभूयते इत्यत्र स्यादिति अनुभवानुकूल व्यापारः प्रतीयते परन्तु अन्वय व्यतिरेकाभ्यां यत्र अनुगच्छति इत्यत्रापि अनुभवार्थस्य प्रत्यायनं स्यात् इति आपत्तिः अतः व्युत्पत्ते विरोधः पुनश्च अनुगच्छति इत्यादावपि अनुभवादि प्रत्यापत्तेः तर्हि अयमपि पक्षः नोचितः तृतीयः पक्षः धातु विशिष्टे माने उपसर्ग विशिष्टे धातौ अयम किम ज्यायां तर्हि अयमपि पक्षः न स्वीकरणीयः कुतः इति चेत् विशिष्टानुपूर्व्याः शक्ततावच्छेदकत्वे विनिगमनाविरहात् अव्यवहितोत्तरत्व संबंधेन अनुविशिष्ट भूशब्दस्य अव्यवहित पूर्वत्व संबंधेन भूशब्द विशिष्टस्य अनोर्व वाचकत्व कल्पने च गौरवात् गौरवस्य विशिष्टस्य प्रकृतित्वाभावेन तदर्थे
प्रत्यार्थ अन्वयानापत्तिरपि दोषः अत्र बोधव्यः। अतः अयमपि दृढ़ीयान पक्षः न संभवति। अतः अनुभवाद्यर्थ निरूपिता शक्ति कुत्र कल्पनीया इति तर्हि धातौ एव उपसर्गस्तु द्योतकाय। पुनः उच्यते अनुभवाद्यर्थ निरूपिता शक्ति धातौ, तर्हि उपसर्गः तत्र किं करोति? तर्हि उपसर्गः तत्र द्योतकत्वेन भवति। अधुना द्योतकत्वस्य स्वरूपं किम् इत्युच्यते? द्योतकत्वं नाम स्वसमभिव्याहृत पदनिष्ठ वृत्त्युद्बोधकत्वम् इति द्योतकत्वम्। पश्यामः अनुभूयते सुखम् इत्यत्र उदाहरणमस्ति। अनुभूयते इति क्रियारूपम्। स्वपदेन अत्र स्वं द्योतकत्वेन अभिमतम् उपसर्गादिपदम्। तत्समभिव्याहृत पदम् धातुपदम्। तन्निष्ठावृत्ति अनुभवाद्यर्थ निरूपिता, अर्थात अनुभवानुकूल व्यापारः अयमर्थः धातुना एव उपस्थाप्यते। तत्र अर्थस्य द्योतकता अनोह विद्यते, परंतु वाचकता तु धातुरेव। तर्हि निर्णयः संजातः यत् अनुभवाद्यर्थ निरूपिता शक्ति धातौ एव, तस्याः उद्बोधकाः उपसर्गादयः निपाताः। अधुना विचार्यते यद्देवमस्ति प्रादीनां द्योतकत्वं भवद्भिः स्वीक्रियते, तेषाञ्च पृथगर्थ अर्थो नास्ति। तर्हि क्रियायोगाभावात् उपसर्गत्वानापत्तिः यत्र तत्र स्यात्। तर्हि इति जिज्ञासायाम् उच्यते यत्र यस्य फलस्य धात्वर्थ व्यापार विशेषणतया प्रतीतिः यत् प्रादिगम्या तत्र तादृशार्थबोधकाः प्रादयः उपसर्ग संज्ञकाः भवन्ति इत्येवं निर्णयः तत्र एतादृशे स्थले कर्तव्यः। पुनः मन्ये यत्र अर्थवैपरीत्यम् अस्ति, यथा भवन्तः विचारयन्तु अष्ठा गतिनिवृत्तौ धातु विद्यते, अस्था धातु अस्ति, तस्य गतिनिवृत्तिरर्थः, परन्तु मूल धातोः गतिनिवृत्तिरर्थः, परन्तु कुत्रचित् गतिरर्थोऽपि दृश्यते। गत्याः आदित्वमपि अर्थरूपेण दृश्यते। तत्र का गतिः इति जिज्ञासायाम् उच्यते अस्ति किम् उदाहरणं? तर्हि पश्यामः प्रादेशं विलिखत् इति अस्ति। प्रादेशं विलिखति इत्यादौ क्रियाविशेषाक्षेपकत्वं द्योतकत्वं। शृण्वन्तु, तत्र अनुभूयते इत्यत्र स्वसमभिव्याहृत पदनिष्ठ वृत्त्युद्बोधकत्वं द्योतकत्वम् आसीत्। अत्र क्रियाविशेषाक्षेपकत्वं द्योतकत्वम् अस्ति इति भवन्तः अवगच्छन्तु। अत्र अस्ति किम्? पि इत्यनेन मानक क्रियाक्षेपकत्वम् आयाति वेः। कुतः इति चेत् प्रादेशस्य लेखनकर्मत्वं न संभवति। अतः लेखनकर्मत्वासंभवेन
कर्मकारक विभक्तेः लिखति इत्यनेन योगाभावात् निश्चयेन अत्र बिहि मानक क्रियाक्षेपकः भविष्यति। एतादृश द्योतकत्व स्वीकारे एव कय्युटोक्तिः अथ शब्दानुशासनम् इत्यस्य संगच्छते। तत्र अथ शब्द द्वारा कय्यटस्य प्रारंभक क्रियाक्षेपकत्वोक्तिः विद्यते। तत्रैव आचार्याः नागेशभट्टाः लिखन्ति यत् एतावतैव द्योतकत्वम् इति भावः इति नागेशभट्ट वचनं तत्रत्यं प्रकारद्वयं द्योतकत्वस्य भवद्भिः अवगतम्। अत्र अपरोपि प्रकारः कुतः इति चेत् यत्र उपसर्गाः निपाताः कर्म प्रवचनीय संज्ञां भजन्ते तत्र किं भविष्यति? तत्र तु क्रियात्वाभावोऽपि भवति। अतः तत्र का गतिः? तर्हि कर्म प्रवचनीय स्थले प्रादिषु निपातेषु उक्त द्विविधस्यापि द्योतकत्वस्य संभावनं न दृश्यते। द्योतकत्वस्य अभावात् तत्र निपातानां द्योतकत्वमिति अनुपपन्नं स्यात् इति चेत् तर्हि वद्मः कर्म प्रवचनीय स्थले द्योतकत्वं नाम किम् इति शृण्वन्तु। संबंध विशेष परिच्छेदकत्वं तत्र द्योतकत्वम्। तो संबंध विशेष परिच्छेदकत्वं चेत् तत्र अस्ति तर्हि पश्यामः। उदाहरणम् अस्ति अनुलक्षणे इत्यस्य जपम् अनुप्रावर्षत्। तो जपम् अनुप्रावर्षत् अत्र अनु कर्म प्रवचनीय शब्दः न क्रिया विशेषताम् आह अपितु क्रियायाः लक्ष्य लक्षण भाव विशेष संबंधस्य परिच्छेदकः। अनेन सुतराम् आयाति कर्म प्रवचनीय संज्ञकानाम् अन्वादीनां द्योतकत्वम्। पश्यामः केचन साक्षात् प्रत्यक्ष तुल्ययोः इति कोश शब्दानुसारं साक्षान् निपातस्य अभिधायाः निर्धारिते हरये नमः गवे नमः यथाक्रमं नमस्कारार्थस्य पूजार्थस्य च प्रसिद्धे सति उपसर्गाणां द्योतकत्वं तदितर निपातानां वाचकत्वम् इत्याहुः। तर्हि अयं पक्षः न जायः। कुतः इति चेत् उपसर्ग निपातयोर्मध्ये वैषम्य नास्ति किमपि मानम्। अतः प्रमाणाभावात् वैषम्यावधारणा नैव अनुकरणीया। यतो हि नामार्थ धात्वर्थयोः भेदेन साक्षादन्वयो अभ्युत्पन्नः इति व्युत्पत्त्या साक्षात्कार रूप निपातार्थस्य व्यापार रूप कृधात्वर्थे अनुकूलत्व संबंधेन अन्वयोपि अनुपपन्नतया अन्यदेतत् साक्षात् अन्वयः अभ्युत्पन्नः परंतु विभक्त्यर्थ द्वारा भवति अन्वयः अन्यदेतत् तत्र विचारः नैव क्रियते। तेन कर्मणि लडादि व्यवस्था अत्रत्या साक्षात् क्रियते इत्यादि वाक्येषु भवति
निपातानां द्योतकत्वमेव इति मतम आश्रित्य, अतः साक्षात्कारादि रूपार्थस्य धातुनैव प्रतिपाद्यतया तादाश्रयस्य गुरोः कर्मत्वं सूपपन्नम् उक्तञ्च भट्टोजी दीक्षितेन भूषण कारिकायां द्योतकाः प्रादयो येन निपातश्चादयस्तथा उपास्येते हरिहरौ लकारो दृश्यते यथा येन हेतुना प्रादयो द्योतकाः तेनैव हेतुना चादयः निपाता अपि द्योतकाः एवं क्रमेण चादीनामपि द्योतकत्वमेव आयाति। सम्प्रति अपराः विचाराः किं द्योतकत्वं भवद्भिः निर्णीतं, परन्तु द्योतकत्व पक्षे एका अपरापि समस्या आयाति, प्रातिपदिक संज्ञा विषयिणी समस्या। यतो हि ते चेत् द्योतकाः अभिधया या अभिधावृत्त्या कस्यचिद् अर्थस्य नौपस्थापकाः, तर्हि लक्षणया वृत्त्या वा शक्त्या वा अर्थवद धातुर प्रत्यय प्रातिपदिकम प्रातिपदिक संज्ञा विधायकेस्मिन् सूत्रे वृत्तिमत्वम् अर्थवत्वम् इति स्वीक्रियते। तर्हि वृत्त्या इमे निपाताः न कमपि अर्थम् उपस्थापयन्ति। अच्छेदेवमस्ति तर्हि अर्थवत्वाभावात् येषां प्रातिपदिक संज्ञा कथं क्रियते कथं च भविष्यति इयं जिज्ञासा अत्र आयाति भवति। तर्हि इति जिज्ञासायां भवन्तः वदन्तु यत् यथा वृत्त्या अर्थमादाय वृत्तिमत्वेन शब्दानां प्रातिपदिक संज्ञा क्रियते भवद्भिः, तथैव द्योत्यार्थमपि आदाय प्रातिपदिक संज्ञा अर्थवधातुर प्रत्यय प्रातिपदिकम् इति सूत्रेण क्रियते। परन्तु समस्येयं खलु यत् तत्र द्योत्यार्थोऽपि संगृहीतोऽस्ति, द्योतकोऽपि अर्थः संगृह्यते तत्र, अत्र केन प्रकारेण कथयिष्यामः। तर्हि प्रातिपदिक संज्ञा तु कर्तव्या एव, अतः तत्र भवद्भिः अवश्यं स्वीकर्तव्यं यत् शक्ति लक्षण द्योतकता अन्यतम संबंधेन वृत्तिमतः शब्द स्वरूपस्य भवति प्रातिपदिक संज्ञा अथवा धातुर प्रत्यय प्रातिपदिकम् इति सूत्रेण एतादृशार्थवत्वस्यैव सूत्रे निविष्टत्वाच्च, अन्यथा केन प्रकारेण प्रातिपदिक संज्ञा भविष्यति चेत् शंकां कुर्वन्तु। तर्हि निपातानां प्रातिपदिक संज्ञा संजाता, परंतु प्रातिपदिक संज्ञा संज्ञायां संजातायां विभक्त्युत्पत्तिः स्यात् एवं नास्ति। तदेव विचार्यते यत् निपातानां प्रातिपदिकत्वेपि तत्र संख्याद्य भावः, तो संख्याद्य भावात् कथं विभक्ति इति चेत्
अव्ययादाप्सुपः इति ज्ञापकात् तत्र विभक्तिरुत्पत्तिरपि कर्तव्या। अत्र वच्मि यत् न च स्वरादीनां सत्वचनानामपि सत्वात् तद्विहित सुबलुक विधानेन चरितार्थस्य तस्य ज्ञापकत्वं न संभवति इति वाच्यं। तर्हि निपातस्य अनर्थकस्य इति वार्तिकात् प्रातिपदिकत्व विधानं कर्तव्यम्। वार्तिकस्य प्रत्याख्यान दशायां कृतद्धित समासाश्च इति अपरं प्रातिपदिक संज्ञा विधायकं शास्त्रं तत्र न्यस्तः चकारः स च अनुक्त समुच्चायकः तेन अनुक्त समुच्चयार्थक चकारेण अनर्थ निपातानामपि संग्रहो अवगन्तव्यः। सम्प्रति न समासे चेत् विचारः क्रियते तर्हि इत्यपि अवगच्छन्तु क्रमेऽस्मिन् यत् न समासेऽपि उत्तर पदार्थ प्राधान्यं भवति। कुतः इति चेत् पूर्व पदार्थनिष्ठ प्रकारता निरूपित विशेषताशाली बोधजनकत्वम् इति खलु उत्तर पदार्थ प्राधान्यं। तत्र वाचकतया पूर्व पदं स्यात् तदैव पूर्व पदार्थ निरूपित उत्तर पदार्थस्य प्राधान्यं भविष्यति। तर्हि तत्र भवन्तः समादधतु यत् तत्रापि द्योत्यार्थमादाय उत्तर पदार्थ प्राधान्यम् उपपादनीयम्। यतोहि पूर्व पदम अन्यय अस्ति किं निपातः तर्हि निश्चयेन तदपि न पदमपि द्योतकमेव। तर्हि पूर्वपदस्य द्योत्यार्थमादायैव तथा च पूर्वपदार्थपदेन वाच्य लक्ष्य द्योत्यात्मकस्त्रिविधोऽपि अर्थो गृह्यते। प्रकृते च यथा अब्राह्मणः अत्र नै समासः न ब्राह्मणः इति अब्राह्मणः तत्पुरुषः न तत्पुरुषः इत्यादौ किं भवति आरोपित ब्राह्मणत्व रूप द्योत्यार्थे प्रकारताया सत्वात् न दोषः। आरोपित ब्राह्मणः इति च तत्र बोधो भवति। अतएव असर्वस्मै असः शिवः अत्र अशः इत्यादौ सर्वनामत्वात् तत्प्रयुक्त कार्य सिद्धिरपि भवति। अत्र पुनश्च प्रतिज्ञापनावसरे यत्र वैपरीत्यमेव खलु अर्थस्य सः विचारः प्रस्तूयते। कुत्र उपसर्गाणां वाचकत्वं न स्वीक्रियेत तर्हि गतिनिवृत्तिवाचकात् अष्टागतिनिवृत्तौ इति धातोः प्रतिष्ठते इत्यादौ कथं गत्यर्थ प्रतीतिः स्यात्। तदाह श्री मन्नागेश भट्टः परमलघुमंजूषायां प्रतिष्ठते इत्यत्र तिष्ठतिरेव गतिवाची धातूनाम् अनेकार्थत्वात्। तात्पर्यम् उपसर्गाणाम् अपरंच उपसर्गाणां द्योतकत्वादेव सुट्कात् पूर्वः उपपदमतिङ् इति सूत्रयोः भाष्ये भाष्यकारेण
पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण इति सिद्धान्तितम्। पश्यामः। अतएव च प्रत्ययः णेरध्ययनम् इत्यादि निर्देशाः अपि संगच्छन्ते। धातुः प्रथमं साधनेन कारक प्रयुक्त लडादिना युज्यते पश्चात् उपसर्गेण कार्यकृत संबंधो भवति। धातुपसर्ग संबंध कृतत्वेन अभिमतो योर्थः तमर्थं धातुपसर्ग संज्ञक शब्दस्य योगं विनापि अभ्यंतरम स्वार्थत्वेन अंगीकृत्य कारकेण युज्यते। अर्थात प्राथम्येन तत्व एवं भवन्तः अवगच्छन्तु इति बुद्धिस्थीकृत्य अर्थात बौद्ध विषयमाश्रित्य लडादि व्यवस्था क्रियते। अनन्तरञ्च सः अर्थः प्रकाशते यथावसरम्। केवलं साधन योगे च साध्य क्रियात्वावगतौ उपसर्ग शब्द योगः न हि केवलं धातुतः सोऽर्थः प्रतीयते। स्वकंठरवेण वदन्ति हरयः वाक्पदीयकाराः। धातोः साधन योगस्य भाविनः प्रक्रमाद्यथा धातुत्वं कर्म भावश्च तथान्यदपि दृश्यताम्। बुद्धिस्थाद् अभिसंबंधात् तथा धातुपसर्गयोः अभ्यन्तरीकृतो भेदः पदकाले प्रकाशते। अर्थात भावि साधन संबंधाश्रयेण धातोः यथा धातुत्वं कर्म भावश्च तथा भावि उपसर्ग संबंधात् उपक्रमे एव विशिष्ट क्रिया वाचकत्वम् इति। तथा च धातुपसर्गयोः संबंधं बुद्धि विषयीकृत्योपसर्गार्थकृतो विशेषो धातुनैव अभ्यन्तरीकृतः पद प्रयोग काले उपसर्ग संबंधे सति प्रकाशते। श्रोतुः उपसर्ग योगात् प्रागेव धातुनैव उपसर्गार्थ विशिष्टः स्वार्थः उच्यते इति। अर्थात उपसर्गार्थ विशिष्टार्थः प्रागेव धातुनैव उपस्थाप्यते तदैव लडादि व्यवस्था अनन्तरं च स्यादिति यथा कालम् इति बौद्ध विषयमादायैव संभविष्यति इति उपसर्गाणां विषये प्रस्तावना विचारः कृतः। अर्थ माने निपात विशेषः केचन चेद विचार्यन्ते तर्हि चंद्रयु मुखम गृह्णन्ति। अर्थात निपात विशेषार्थ निर्णय क्रमे इव शब्दस्य द्योतकत्वं प्रस्तूयते विचार्यते। चंद्रयुमुखम इत्यादौ चंद्रपदस्य स्वसदृशे चंद्रनिष्ठ प्रतियोगिता निरूपक सादृश्यवती अप्रसिद्धा शक्ति लक्षण इति। कुतः एतादृशः अर्थः आयाति तर्हि नैयुक्तम् अन्य सदृशाधिकरणे तथा ह्यर्थगति इति न्यायात्। अर्थात नयुक्तम इव युक्तं च पदम स्वबोध्यार्थ भिन्नस्य स्वबोध्यार्थ सदृशस्य च बोधकं भवति। नयु पदयोः तात्पर्य ग्राहकत्वम्
तात्पर्यग्राहकत्वं नाम स्वसमभिव्याहृत पश्यन्तु द्योतकत्वमेव अस्ति विशेष निपाता नाम अपि तो स्वसमभिव्याहृत पदस्य अर्थांतर शक्ति द्योतकत्वम् इत्येव खलु नयः तात्पर्यग्राहकत्वम् इव पदस्य इव निपातस्य द्योतकत्वम् एतादृशस्थले सादृश्यं सादृश्य प्रतियोगितावच्छेदक व्यापकीभूत धर्मेण ग्राह्यं प्रकृते च आह्लादकत्वं तथा विधो धर्मः। स्वयं नागेश भट्टः इव शब्दस्य उपमानता द्योतकत्वं स्वीकरोति। तर्हि जिज्ञासा भवति उपमानत्वं किम्? तर्हि उपमानत्वं चात्र उपमानोपमेय उभय वृत्ति साधारण धर्मवत्व विशिष्ट स्वल्प भेदवत् इतर परिच्छेदकत्वम् इति। उपमेयत्वं च उभय वृत्ति साधारण धर्मवत्व विशिष्टं परिच्छेद्यत्वम्। तर्हि उपमानं परिच्छेदकं भवति, उपमेयं परिच्छेद्यं भवति। चन्द्रयुमुखम् इत्यत्र उभयनिष्ठ आह्लादकत्व रूप साधारण धर्मवत्वेन स्वल्प भेदवन्मुख परिच्छेदकत्वं चन्द्रस्य इति सुतराम उपमानत्वम् आयाति। एवमेव आह्लादकत्व रूप साधारण धर्मवत्वेन परिच्छेद्यत्वं मुखस्य इति उपमेयत्वम् आयाति। साधारण धर्म संबंध विषय चेत् ब्रूमः तर्हि विशेष विशेषणतया अस्यान्वयो भवति। इत्थञ्च चंद्र इव आह्लादकं मुखम इत्यादौ आह्लादकोपमान भूत चंद्राभिन्नम आह्लादकं मुखम इति चंद्रयुमुखम आह्लादयति इत्यत्र च उपमान भूत चंद्र कर्तृक आह्लादा भिन्नो मुख कर्तृक आह्लाद इति च बोधो भवति। एतत् सर्वम् उपमानानि सामान्यवचनैः इत्यत्र भाष्ये स्पष्टम्। निष्कर्षतः चेत् ब्रूमः तर्हि शृण्वन्तु वच्मि। विषयेऽस्मिन् निपातार्थ विमर्श विषये निष्कर्षः चेद् क्रियते प्रस्तूयते तर्हि विषयेऽस्मिन् पक्षत्रया शास्त्रेषु दृश्यते। कुत्रचित् प्रकर्षादयोऽर्थाः केवल धातुतो अप्रतीत्या निपातोपसर्ग संबंधात् तदवगमः इत्युपसर्गाणां विशेषार्थ द्योतकत्वमेव। तथा च उदाहरणं प्रजयति इत्यत्र प्रकृष्टजयं द्योतयति तदुक्तं हरिणा क्वचित् संभाविनो भेदाः केवलैरनिदर्शिताः उपसर्गेण संबंधे व्यज्यन्ते प्रपराधिना इति प्रथमः। सच सवाचको विशेषाणां संभवाद्योतकोऽपि वा इति कारिकया क्वचिच्च उपसर्गाणां वाचकत्वमपि यथा प्रतिष्ठते प्रतिष्ठते इत्यादि अस्था धातोः गति निवृत्तिवाचकत्वं प्रशब्दस्य तु गति वाचकत्वम्
इति द्वितीयः। तृतीये सम्मिल्य धातुपसर्गौ अर्थं प्रतिपादयतः। उपसर्गस्तु शक्तिमात्रं कुरुते इति अर्थाभिधाने सहकारिणः उपसर्गाः उक्तञ्च वाक्यपदीये शक्त्याधानाय धातुर्वा सहकारी प्रयुज्यते इति। तो उल्लिखितेषु पक्षेषु कः पक्षः श्रेयान् इति विमर्श चर्चायाम् उपसर्गाणां द्योतकत्वमेव उचितम् इति धातोः। तो अच्छा, पुनः प्रतिष्ठिते इत्यत्र का गतिः? तो तत्र तु अष्टागति निवृत्तौ इति। तो इति धातोः भाष्य तात्पर्यम् अवधार्य पुनश्च उक्तमपि धातूनाम् अनेकार्थत्वाच्च गतिरर्थो धातोः एव सिद्धान्तिकः उपसर्गश्च द्योतकः एव स्यादिति हरिकारिकायां। तो वा तत्रापि सवाचको विशेषाणां संभवात् द्योतकोऽपि वा। तो वा इति विकल्पः तत्र प्रस्तूयते, तर्हि तेन वाचकः इत्येव पक्षः श्रेयान् खलु। पुनश्च एतत् सर्वं प्रायशः अभवत्। पुनश्च प्रशब्दस्तु तस्य द्योतकः वाक्यपदीयेऽपि उच्यते। स्थादिभिः केवलैर् यच्च गमनादिर्न गम्यते तत्र अनुमानाद् द्विविधात् तद्धर्म प्रादिरुच्यते। अर्थात तिष्ठतिर गति निवृत्ति प्रसिद्ध्या अभिदधाति, अतः केवलेन तेन गमनं न प्रतिपाद्यते। अनेकार्थाः धातव इति कृत्वा अनुमानाद् गतिवाचकत्वमपि तस्य व्यवस्थाप्यते। उपसर्गस्तु तद्योतका एव पुनः पुनः प्रतिपादितम्। तर्हि चादिनिपातानामपि विषये चेत् ब्रूमः, तर्हि तत्रापि त्रयः पक्षाः आगच्छन्ति। परन्तु तत्रापि भवन्तः अवगच्छन्तु यत् यथा केषाञ्चित् विषये वाचकत्वं स्वयं वाक्यपदीकाराः वदन्ति, निपाताः द्योतकाः केचित् पृथगर्थाभिधायिनः आगमा इव केऽपि स्युः सम्भूय अर्थस्य वाचकाः। तर्हि अत्रापि तादृशाः एव त्रयः पक्षाः आयान्ति। परन्तु अत्रापि कः श्रेयान् मार्गः? तर्हि अत्रापि भवन्तः द्योतकत्वमेव अर्थात् द्योतक पक्षः एव श्रेयान् इति कृत्वा पुनः एकदा संस्कृत अकादम्यै हरियाणा संस्कृत अकादम्यै हार्दं धन्यवादं विज्ञाप्य तत्रत्यान् विदुषः प्रथितचारुचरित्रान् निर्देशकान् डॉक्टर दिनेश शास्त्री महोदयान् प्रणम्य अभिनन्द्य च तथा च अस्य कार्यक्रमस्य संयोजकान् समन्वयकान् अभिनन्द्य स्ववाचा विरमामि। पुनः एकदा सर्वेभ्यो नमो नमः।